दश दिशं रक्ष कुर्वन्तु देवतागुणाः। ॐ प्रणमन्त्रस्य प्रजापति ऋषिः। ॐ भूतशुद्धिमन्त्रस्य तल्लक्ष्मणा ऋषिः। पुरुषप्रसन्नः सत्योर्जवन्तः पुरुषबीजं प्रकृतिशक्तिः मम भूतशुद्ध्योऽभिनियोगः भूरज्ञात्मने अङ्गुष्ठाभ्यां नमः। ॐ भुवः प्रजापत्याग्नि तर्जनीभ्यां स्वाहा। ॐ स्वामग्नः मध्यमाभ्यां ॐ महपृथिव्यात्मने अनामिकाभ्यां ॐ धनः ब्रह्मणे सूर्यात्मने कनिष्ठाभ्यां ॐ तपः पद्यात्मने कल्रोष्ठाभ्यां अस्त्राय पदे ॐ हृदाय नमः शिरसे स्वाहा शिखाय भूषणे कवचाय चन्द्राभ्यां रोषाभ्यां अस्त्राय पदे ध्यानम्। महाकमलज्योति निर्गुण हंसरूपं भवभवनसारं चिन्तये आत्मरूपम्। प्रकाशितम् ऊर्ध्वकमलं धात्वाकृतकर्णिकायां दिवशिखाकारं दिवात्मानं सुषुम्नहं सज्जमन्त्रेण संयुज्य तत्रैव आकाश वायु तेजो जल पृथिवी स्वचक्षुरसमाघ्राण वाक् पाणि पाद पायु वस्त्रवचनादान गते विसर्ग शब्द स्वस्वरूप रसगन्धात्मकानि पञ्चविंश तत्त्वानि प्रकृति मन बुद्धि अहङ्काराणि यस्मात् बीजभावानि विचिन्तय पापपुरुषं ध्यानम्। कामकुक्षौ स्थितं पापं पुरुषं गुरुतर्पा परिचयं तत्सर्गं पदद्वन्द्वमङ्गप्रत्यङ्ग पाठकम् उपपाठकं रोमानक्तं रक्तसुष्ठु विलोचनं खड्गं कर्मं धर्मं पूर्णं मुष्टं परिमाणिकं मधोमुखं दृष्टवन्नं कामकुक्षौ विचिन्तयेत्। ॐ वायुदेवता नमः पापयुक्त शरीर शोषणे विनियोग ॐ जं जं राम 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 राम। ଏଇନେ ଖାଲି ରଖି କିଏ ଦେଖେ? ହଁ, ଗୋଟେ 3 ଦିନ, 3-4 ଦିନ ଯାର ସବୁ ଯାକ ରଖି ରଖି ଗୋଟେ କରି ଛାଡ଼ି। ତାହେଲେ ଠିକ ରହିବ। ॐ जं रं रं बं सं सं हं लं जं सं च बुद्धिमनोऽहङ्कार चितात्मने अस्त्राय फट। कृष्णाभ्यमस्त्राय फट्। ॐ रक्ताम्बुधिस्तपतल सदरुणा सनजातिरूढा कराब्जये पाशं कुदण्डमेको भवगुणमथनं शाङ्कुशं पञ्चवा बिभ्राणं श्रुकपालं त्रिलसिता पीनवचो हाट्या। କେତେ ଛାଡ଼ା ହେଇଛି। ବିଷ୍ଣୁ ବ୍ରହ୍ମା ଋଷି ଗାୟତ୍ରୀ ଛନ୍ଦ ମାତୃକା ସରସ୍ୱତୀ ଦେବତା। ମାତୃକା।